एवं पूर्वगता विधिविशेषण विशिष्टायां शुभपुण्यतिथौ नाम गोत्र गोत्र नागसगोत्राय धनेश्वर दासोऽहं पूर्वसङ्कल्पित विष्णु भागवत पाठन पठन कर्म कर्तृ। नमो जगदानंद कंदाय प्रणतार्तिहराय च नीलाचलनिवासाय जगन्नाथाय ते नमः। ବୋଲାନନ୍ଦେ କବା। ହରି ବୋଲ। ଆଉ ଫୁଲ ମାଳ ଦେବୁ ଟିକେ। ଗୋତ୍ର କୁହନ୍ତୁ, ପରାଶର ଗୋତ୍ର। विष्णुर् नमः हृदयत्यादि एवं पूर्वगताः विधिविशेषण विशिष्टाय शुभपुण्यतिथौ पराशर सगोत्र श्रीमान नाम गोत्र कुह। ପରାଶର ଗୋତ୍ର। पराशर सगोत्र श्रीमान ପୂର୍ଣ୍ଣଚନ୍ଦ୍ର। पूर्णचंद्र देव शर्मण ब्राह्मण अर्जित अर्जित ब्राह्मण अर्जितं अर्जिताय तुभ्यं। ଗୋତ୍ର ନାମ ଗୋତ୍ର। ଉଦାମଚନ୍ୟଙ୍କ ପାଖରେ ଗୋତ୍ର ତମର। ଭରଦ୍ୱାଜ। ବିଷ୍ଣୁର୍ ନମଃ ହୃଦୟତ୍ୟାଦି ଏବଂ ପୂର୍ବଗତାः ବିଧିବିଶେଷଣ ବିଶିଷ୍ଟାୟାଂ ଶୁଭ ପୁଣ୍ୟତିଥौ ନାମ ଗୋତ୍ର ଭରଦ୍ୱାଜ ଗୋତ୍ରାୟ ଗୋତ୍ର ପରାଶର ଗୋତ୍ରାୟ ଚତୁର୍ବେଦାନ୍ତର୍ଗତ କଣ୍ୱ ଶାଖା ସାକେତ ଅନ୍ୟାୟ ପ୍ରଣତାର୍ତି ହରାୟ ଚ ନୀଳାଚଳ ନିବାସାୟ ଜଗନ୍ନାଥାୟ ତେ ନମଃ। ବୋଲାନନ୍ଦ ହରି ବୋଲ।